गोपी गीतम गोप्य उचुः जयति तेधिकं जन्मना व्रजः श्रयत इन्दिरा शश्वदत्र हि दयितदृश्यतां दिक्षुतावकाः त्वयि धृता सवास्त्वां विचिन्वते शरदुदाशये साधु जात सत् सरसिजोदर श्रीमुषादृशा सुरतनाथ ते शुल्कदासिका वरदनिघ्नतो नेह किं वदः विषजलाप्यया व्यालराक्षसात् वर्षमारुतात् वैद्युतानलात् वृषमयात्मजात् विश्वतो भयात् वृषभते वयं रक्षितामुहुः न खलु गोपिकान् नन्दनो भवान् अखिलदेहिनाम् अन्तरात्मदृक् विघ्नसार्थितो विश्वगुप्तये सख उदेयिवान् सात्वतां कुले विरचिताभयम् व्रश्निधूर्यते चरणमीयुषां संस्रतेर्भयात् करसरोरुहं कान्तकामदं शिरसि देहिनः श्रीकरगृहं व्रजजनार्तिहन् वीरयोषितां निजजनस्मयध्वंसनस्मिता भज सखे भवात् किङ्करिस्मनो जलरुहाननं चारुदर्शय प्रणतदेहिनां पापकर्षनं तृणचरानुगं श्रीनिकेतनं फणिफणार्पितं ते पदाम्बुजं कृणुकुचेषु नः क्रन्दिहृच्छयं मधुरया गिरा वल्गुवाक्यया बुधमनोज्ञया पुष्करे क्षणा विधिकरीरिमा वीरमुह्यतिः अधरसीधुना प्याययस्वनः तव कथामृतं तप्तजीवनं कविभिरीडितं कल्मषापहं श्रवणमङ्गलं श्रीमदाततं भुवि गृणन्ति ते भूरिदा जनाः प्रहसितं प्रिय प्रेमवीक्षणं विहरणं च ते ध्यानमङ्गलं रहसि संविदो या हृदि स्पृशः कुहकनो मनः क्षोभयन्ति हि चलसि यद्व्रजात् चारयन् पशून् नलिनसुन्दरं
वर्धते पदम् शीलतृणाङ्कुरैः सीदतीति नः कलिलतां मनः कान्तगच्छति दिनपरीक्षये नीलकुन्तलैः वनरुहाननं विभ्रदाव्रतं घनरजस्वलं दर्शयन्मुहुः मनसि न स्मरं वीरयच्छसि प्रणतकामदं पद्मजार्चितं धरणिमण्डनं ध्येयमापदि चरणपङ्कजं शन्तमं च ते रमणनस्तनेष्वर्पयाधिहन् सुरतवर्धनं शोकनाशनं स्वरितवेणुना सुष्टुचुम्बितम् इतररागविस्मारणं ऋणां वितरवीरनास्ते धरामृतम् अटति यद्भवान् अहिनकाननं त्रुटिर्युगायते त्वामपश्यतां कुटिलकुन्तलं श्रीमुखं च ते जड उदीक्षतां पक्ष्मकृद्रशां पतिसुतान्वय भ्रातृबान्धवान् अतिविलङ्घ्यते त्यच्युता गताः गतिविदस्तवोद्गीतमोहिताः कितवयोषितः कस्त्यजेन्निषि रहसि संविदम् हृच्छयोदयं प्रहसिताननं प्रेमवीक्षणं बृहदुरश्रियो वीक्ष्यधामते मुहुरति स्पृहा मुह्यते मनः व्रजवनौकसां व्यक्तिरङ्गते व्रजिनहन्त्यलं विश्वमङ्गलं त्यजमनाक्चनः त्वत्स्पृहात्मनां स्वजनहृद्रुजां यन्निषूदनम् यत्ते सुजातचरणाम्बुरुहंस्तनेषु भीताशनैः प्रियदधीमहि कर्कशेषु तेनाटवीमटसि त्वयथ तेन किंस्वित् कूर्पादिभिर्भ्रमति दीर्भवदायुषां नः इति श्रीमद्भागवत महापुराणे पारमहंसयां संहितायां दशमस्कन्धे पूर्वार्धे रासक्रीडायां गोपीगीतं नाम एकत्रिंशोऽध्यायः।